यजुर्वेदमन्त्रः। ॐ भद्रङ्गाग्नेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गै दृष्टुवाक्मुखस्तनोभिर्व्यसेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा जतरा नश्चग्राजरसन्दनूनाम् पुत्रासु तत्र पितरो भवन्ति मानो मत्यारीरिहतायुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनितपम् द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोहदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भजन्नः पशुभ्यः विश्वानि देव सवितुर्दुरितानि पराशुव जद्वदरन्तन्न आशुव। ॐ शान्तिः शान्तिः शान्तिः।